यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः तस्यै श्रीमदयोध्यायै नित्यं भूयात्सु मङ्गलम्। श्रीरामजन्मभूमिर्या महावैभवभूषिता तस्यै श्रीमदयोध्यायै नित्यं भूयात्सु मङ्गलम्। या युक्ता ब्रह्मधर्मज्ञैर्भक्तैश्च कर्मवेत्तृभिः तस्यै श्रीमदयोध्यायै नित्यं भूयात्सु मङ्गलम्। या देवमन्दिरैर्दिव्या तोरणध्वजसंयुता तस्यै श्रीमदयोध्यायै नित्यं भूयात्सु मङ्गलम्। साधुभिर्दानिभिर्या च देववृन्दैश्च सेविता तस्यै श्रीमदयोध्यायै नित्यं भूयात्सु मङ्गलम्। सिद्धिदा सौख्यदा या च भक्तिदा मुक्तिदा तथा तस्यै श्रीमदयोध्यायै नित्यं भूयात्सु मङ्गलम्। द्वारपीठेश्वर श्रीमद्योगानन्दार्यनिर्मितं पठतां मङ्गलाय स्यादयोध्यामङ्गलं शुभम्।